श्रीगुरुभ्यो नमः। अयि विद्वद्वरेण्याः डॉक्टर सचिन कठाळेवर्याः परमेश्वरप्रसादात् प्राप्तसुबुद्धयः शास्त्राधुनिकविषयगतविद्वत्ताप्रवीणाः महाराष्ट्रराज्यीय सांस्कृतिकराजधान्यां नागपुरनगर्यां जनिं लब्ध्वा आरम्भिकशिक्षामधिगत्य अथर्ववेदीयवनस्पतिविज्ञानमिति निगूढवैदिकविज्ञानविषये प्रगल्भसंशोधनात्मकप्रबन्धेन विद्यावारिधि उपाधिं सम्प्राप्य 5,200तमवर्षादारभ्य अद्य यावत् संस्कृतमातुश्चरणकमलयोः समर्पितस्वजीवनाः भारतमातृसेवादीक्षिताः नगरप्रान्तदेशस्तरेषु सुरभारत्याः सम्भाषणवर्गाणां सुष्ठुसञ्चालनपुरस्सरं प्रतिगृहं प्रतिजनञ्च व्यावहारिकसंस्कृतप्रचारणप्रसारणमहायज्ञप्रधानहोतारः संस्कृतभारत्याः विदर्भकोङ्कणप्रान्तयोः सङ्घटनमन्त्रित्वकौशलेन नूतनकार्यकर्तृनिर्माणनिपुणाः आभारतं संस्कृतज्ञानप्रभाप्रसाररताः समस्तसंस्कृतव्रतीनां श्रद्धास्पदाः भारतीयज्ञानपरम्परायां वैविध्यमानानां विज्ञानविषयाणां सुप्रसिद्धग्रन्थप्रकाशनकार्ये कृतभूरिपरिश्रमाः समग्रजगति परमलोकप्रियसम्भाषणसन्देशमासिकपत्रिकायाः सहसम्पादकतया संस्कृतभाषां जनभाषां कर्तुम् अहर्निशं यतमानाः समाजे सर्वत्र संस्कृतप्रसारमेव एकमात्रमहोद्देश्यं मन्वानेषु संस्कृतभारतीसेवनाद् आत्मजीवने सार्थकताम् आनीतवत्सु कार्यकर्तृष्वन्यतमाः निजज्ञानविज्ञानविनयवात्सल्यौदार्य गुणैर्लोकसुप्रियाः अदम्योत्साहसमन्वितनित्यनिरलसतया अनवरतप्रवाहितसंस्कृतसुरधुनीसेवया आत्मजीवनधन्यमन्यमानाः संस्कृतमातृचरणकमलचञ्चरिकाः राष्ट्रीयसङ्घटनकुशलाः संस्कृतभाषां जगद्विलसितां वीक्षितुं काङ्क्षमाणाः डॉक्टर सचिन कठाळे महाभागाः कविकुलगुरु कालिदास संस्कृतविश्वविद्यालयेन अस्मिन् मङ्गलमये वर्षे युवसंस्कृतविद्वत्संवर्गे महाकविकालिदास संस्कृतव्रती राष्ट्रीयपुरस्कारेण सानन्दं सप्रश्रयं च सम्माननीक्रियन्ते।